गोप्रार्थना। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्दिताय कृष्णाय गोविन्दाय नमो नमः। कीर्तनं श्रवणं दानं दर्शनं चापि पार्थव गवां प्रशस्यते वीर सर्वपापहरं शिवं। घृतक्षीरप्रदा गावो घृतयोन्यो घृतोद्भवाः घृतनद्यो घृतावर्तस्तामे सन्तु सदा गृहे। घृतमे हृदये नित्यं घृतनाभ्यां प्रतिष्ठितं घृतं सर्वेषु गात्रेषु घृतं मे मनसि स्थितं। गावो ममाग्रतो नित्यं गावः पृष्ठत एव च गावो मे सर्वत चैव गवां मध्ये वसाम्यहम्। इत्याचम्य जपे सायं प्रातश्च पुरुषः सदा यदह्नात् कुरुते पापं तस्मात् परिमुच्यते।